चतुर्दशः सर्गः सम्मुहूर्तमिव ध्यात्वा मनसाच्छाधिगम्यताम् अवप्लुतो महातेजाः प्राकारं तस्य वेश्मनः स तु संहृष्टः सर्वाङ्गः प्राकारस्थो महाकपिः पुष्पिताग्रान् वसन्तादौ ददर्श विविधान् द्रुमान् सालान् शोकान् भव्यांश्च चम्पकांश्च सुपुष्पितान् उद्दालकान् नागवृक्षांश्चोतान् कपिमुखानपि तथा भ्रवण सम्पन्नान् लताशतसमन्वितान् ज्यामुक्तैव नाराचः पुप्लुवे वृक्षवाटिकां सप्रविश्य विचित्रां तां विहगैरभिनादितां राजतैकाञ्चनैश्चैव पादपैः सर्वतो वृताम् विहगैर्मृगसङ्घैश्च विचित्रां चित्रकाननाम् उदितादित्यसङ्काशां ददर्श हनुमान् बली वृतां नानाविधैर्वृक्षैः पुष्पोपगफलोपगैः कोकिलैर्भृङ्गराजैश्च तैर्नित्यनिषेविताम् प्ररुष्टमनुजां काले मृगपक्षिमदकुलां मत्तबर्हिणसङ्घुष्टां नानाद्विजगणायुतां मार्गमाणो वरारोहां राजपुत्रीमनिन्दितां सुखप्रसुप् तान् विहगान् बोधयामास वानरः उत्पतद्विजगणैः पक्षैर्वातैः समाहताः अनेकवर्णा विविधा मुमुचु पुष्पवृष्टयः पुष्पावकीर्णशुशुभे हनुमान् मारुतात्मजः अशोकवनिकामध्ये यथा पुष्पमयो गिरिः देशस्सर्वाभिधावन्तं वृक्षखण्डगतं कपिं दृष्ट्वा सर्वाणि भूतानि वसन्त इति मे निरे वृक्षेभ्यः पतितैः पुष्पैर् अवकीर्णा पृथक्विधैः रराजवसुधा तत्र प्रमदेव विभूषिता तरस्विना ते तरसा बहुकम्पिताः कुसुमाणि विचित्राणि सस्रुजुक्कपीना तदा निर्धूतपत्रशिखराः शीर्णपुष्पफलद्रुमाः निक्षिप्तवस्त्राभरणाः धूर्था इव पराजिताः हनुमता वेगवता कम्पितास्तेन गोत्तमाः पुष्पपत्रफलान्याशु मुमुचु फलशालिनः विहङ्गसङ्घैर्हीनास्ते स्कन्धमात्राश्रया द्रुमाः बभूवुरगमा सर्वे मारुतेन विनिर्धुताः विधूतकेशीवतेर्यथा मृदितवर्णका निपीतशुभदन्तोष्टी नकैर्दन्तैश्च विक्षता ततालाङ्गूलहस्तैस्तु चरणाभ्यां च मर्दिता
महालतानां दमानि व्यधमत्तरसा कपिः यथा प्रावृषि वेगेन मेघजालानि मारुतः सत्तत्र मणि भूमिश्च सत्तत्र मणि भूमिश्च राजतिश्च मनोरमाः तथा काञ्चन भूमिश्च विचरन् ददृशे कपिः वापिश्च विविधाकाराः पूर्णापरमवारिणा महार्हैर्मणिसोपानैरुपपन्नास्ततस्ततः मुक्ता प्रवालसिकताः स्फाटिकान्तरकुट्टिमाः काञ्चनैस्तरुभिश्चित्रैः तीरजैरुपशोभिताः बुद्धपद्मोत्फलवनाश्चक्रवाकोपशोभिताः नत्यूहरुतसङ्घुष्टा हंससारसनादिताः दीर्घाभिर्द्रुमयुक्ताभिः सरिद्भिश्च समन्ततः अमृतोपमतो याभिः शिवाभिरुपसंस्कृताः लताशतैरव तथाः सन्तानकुसुमावृताः नानागुल्मावृतवनाः करवीरकृतान्तराः ततोऽम्बुधरसङ्काशं प्रवृद्धशिखरं गिरिं विचित्रकूटं कूटैश्च सर्वतः परिवारितं शिलागृहैरवततं नानावृक्षसमावृतं ददर्श कपीशार्दूलो रम्यं जगति पर्वतम् ददर्श च जगात्तस्मान्नदीं निपतितां कपिः अङ्कादिव समुत्पत्य प्रियस्य पतितां प्रियां जले निपतिताग्रैश्च पादपैरुपशोभितां भार्यमाणामिव क्रुद्धां प्रमादां प्रियबन्धुभिः पुनरावृत्ततोयां च ददर्श स महाकपिः प्रसन्नामिव कान्तस्य कान्तां पुनरुपस्थितां तस्यादूरात् स पद्मिन्यो नानाद्विजगणायुताः ददर्श कपीशार्दूलो हनुमान्मारुतात्मजः कृत्रिमां दीर्घिकां चापि पूर्णां शीतेन वारिणा मणिप्रवरसोपानां मुक्तासिकतशोभितां विविधैर्मृगसङ्घैश्च विचित्रां चित्रकाननां प्रसादैसुमहद्भिश्च निर्मितैर्विश्वकर्मणा काननैकृत्रिमैश्चापि सर्वतः समलङ्कृतां एकेचित् पादपास्तत्र पुष्पोपगफलोपगाः सच्छत्रासवितर्दिकाः सर्वे सौवर्णवेदिकाः लताप्रताणैर्बहुभिः पर्णैश्च बहुभिर्वृतां काञ्चनीं शिंशपामेकां ददर्श स महाकपिः
Vratam hema mayi bhistu vedika bhi samantataha so pasyad bhumi bhagamscha naga prasra vanhanicha suvarna vrakshana paran dadarsha shikhi sannibhan tesham drumanam prabhaya mero riva mahakapihi amanyata tadaviraha kanchano smiti sarvataha tan kanchanan brakshaganan marutena prakampitan kinkini shata nirghoshan drishtva vismaya magamat supushpita gran ruchiran tarunankura pallavan tamaruhya mahavegaha shimshapam paranasamrutam ito drakshyami vaidehim rama darshana lalasam itascetasce dukkhartam sampatantem yadruchaya ashoka vanika cheyam drudham ramya duratmanah chandanais champakais chapi bakolais cha vibhushita iyam cha nalini ramya dvija sangha nishevita imam saraja mahishi nunameshyati janaki sarama raja mahishi raghavasya priyasati vana sanchara kushala dhruvameshyati janaki athava mruga shavakshi vanasyasya vichakshana vanameshyati sadyeha dramachinta sukarshita ramashokha bhisantapta sadevi vamalochana vanavasarata nityam eshyate vanacharini vane charanam satatam nunam spruhayate pura ramasya daitacharya janakasya sutasati sandhyakala manashyama dhruvameshyati janaki nadim chemam shuvajalam sandhyarthe varavarnini tasyaschapyanurupeyam ashokavanikashubha shubhaya pativendrasya patni ramasya sammata yade jivati sadevi taradhipani bhanana agamishyati savashyam imam shita jalam nadim evam tumatva hanuman mahatma pratekshamano manujendra patnim avekshamanascha dadarsha sarvam supushpite parna ghane nilinaha ityashe shrimad ramayane valmiki adi kavye sundara kande chaturdashah sargah